दक्षिणामूर्तिस्तोत्रम् उपासकानां यदुपासनीयम् उपातवासं वटशाखिमूले तद्धाम दाक्षिण्यजुषा स्वमूर्त्या जागर्तु चित्ते मम बोधरूपम् अद्राक्षम् अक्षीणदयानिदानम् आचार्यम् आद्यं वटमूलभागे मौनेन मन्दस्मितभूषितेन महर्षिलोकस्य तमोनुदन्तं विद्रावित अशेषतमो गुणेन मुद्राविशेषेण मुहुः मुनीनां निरस्य मायां दयया विदत्ते देवः महान् तत्त्वमसि इति बोधम् अपारकारुण्यसुधातरङ्गैः अपाङ्गपातैः अवलोकयन्तं कठोरसंसारनिधागतप्तान् मुनीनहं नौमि गुरुं गुरूणां मम आद्यदेवः वटमूलवासी कृपाविशेषात् कृतसन्निधानः ओङ्काररूपाम् उपदिश्य विद्याम् आविद्यक द्वान्तम् अपाकरोतु कलाभिः इन्दोः इव कल्पित अङ्गं मुक्ताकलापैः इव बद्धमूर्तिम् आलोकये देशिकम् अप्रमेयम् अनादि अविद्यातिमिरप्रभातम् स्वदक्षजानो स्थितवामपादं पाद उदर अलङ्कृत योगपट्टम् अपस्मृतेः आहितपादम् अङ्गे प्रणौमि देवं प्रणिधानवन्तम् तत्त्वार्थम् अन्ते वसतां ऋषीणां युवापि यस्सन् उपदेष्टुमीष्टे प्रणौमितं प्राक्तन पुण्यजालैः आचार्यम् आश्चर्यगुण अधिवासम् एकेन मुद्रां परशुं करेण च अन्येन मृगं ददानः स्वजानुविन्यस्तकरपुरस्तात् आचार्यचूडामणिः आविरस्तु आलेपवन्तं मदनाङ्गभूत्या शार्दूलकृत्या परिधानवन्तम् आलोकये कञ्चन देशिकेन्द्रम् अज्ञानवाराकर बाडवाग्निम् चारुस्मितं सोमकला अवतंसं वीणाधरं व्यक्तजडाकलापम् उपासते केचन योगिनः त्वाम् उपातनाथानुभवप्रमोदम् उपासतेयं मुनयः शुखाद्याः निराशिषः निर्ममता अधिवासाः तं दक्षिणामूर्तितनुं महेशम् उपास्महे मोहमहा आर्तिशान्त्यै कान्त्या निन्दितकुन्दकन्दलवपुः न्यग्रोधमूले वसन् कारुण्यामृतवारिभिः मुनिजनं सम्भावयन् वीक्षितैः मोहध्वान्तविभेदनं विरचयन् बोधेन दत्तादृशाः देवः तत्त्वमसि इति बोधयतु मां मुद्रावतापाणिना अगौरगात्रैः अललाटनेत्रैः अशान्तवेषैः अभुजङ्गभूषैः अबोधमुद्रैः अनपास्तनिद्रैः अपूर्णकामैः अमरैः अलम्नः दैवतानि कति सन्ति च अवनौ नैवतानि मनसः मतानि मे दीक्षितं जडदियाम् अनुग्रहे दक्षिण अभिमुखे मुखमेव दैवतम् मुदिताय मुग्धशशिना अवतंसिने बसित अवलेप रमणीयमूर्तये जगदि इन्द्रजालरचना पठीयसे महसे नमो अस्तु वटमूलवासिने व्यालम्बिनीभिः परितः जटाभिः कलावशेषेण कलाधरेण पश्यन् ललाटेन मुखेन्दुना च प्रकाशसे चेतसि निर्मलानाम् उपासकानां त्वम् उमासहायः पूर्णेन्दुभावं प्रकटीकरोषि यद् अद्य ते दर्शनमात्रतो मे द्रवति अहो मानसचन्द्रकान्तः यस्ते प्रसन्नाम् अनुसन्ददानः मूर्तिं मुदा मुग्धशशाङ्कमौलेः ऐश्वर्यम् आयुः लभते च विद्याम् अन्ते च वेदान्तमहारहस्यम्।